अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ प्रमुखाः वार्ताः। असम केरलम राज्ययोः अथ पुदुच्चेरी विधानसभा निर्वाचनेभ्यः मतदानं सद्य अनन्तरम् एव स्यात् समारब्धम्। हिमंता, गौरव गोगोई, पी विजयन, राजीव चंद्रशेखर, एन रंगासामी इत्येतान् समेत्य 99,018 प्रत्याशिनां भविष्यति राजनीतिकः भाग्यनिर्णयः। पश्चिमबंगाले पुनः अपि अद्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः आयोजिताः स्युः तिस्रः जनसभाः। तत्रैव पानीहाटी इत्येतस्मिन् स्थले ममता बैनर्जी इत्येषा कुर्यात् निर्वाचनप्रचारम्। तमिलनाडुराज्ये तावत् मुख्यमन्त्रिणः स्टालिन इत्येतस्य प्रचारयात्रा अस्ति सुनिश्चिता। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रभृति करोति मॉरिशस संयुक्तारबामीरात देशयोः चतुर्दिनात्मिकीं यात्राम्। मॉरिशस देशे हिंद महासागर सम्मेलने भवेत् असौ सम्मिलितः। ईरान देशेन पुनः पिनद्धः होर्मुज़ स्ट्रेट इत्याख्यः मार्गः। लेबनान क्षेत्रमालक्ष्य इस्राएल देशेन कृतस्य आक्रमणस्य अनन्तरं गृहीतङ्गतः निर्णयः। तावत् ट्रम्प नेतन्याहू इत्येताभ्यां कथितं युद्धविरामोल्लङ्घने नैव सम्मिलितः हिजबुल्ला इत्येषः। क्रीडावार्तायाम् एशिया मल्लयुद्ध प्रतियोगितायां भारतेन विजितानि इतोपि 3 पदकानि। नितेशः रजतपदकं, सचिन, प्रिंस इत्येताभ्यां च प्राप्तं कांस्यपदकम्। साम्प्रतं यावत् भारतेन आहत्य विजितानि 5 पदकानि। साम्प्रतं वार्ताः विस्तरेण। असम केरलं राज्ययोः अथ केन्द्रशासिते प्रदेशे पुदुच्चेरी इत्यत्र विधानसभा निर्वाचनाय अद्य मतदानं कतिपयकालानन्तरम् एव समारब्धं स्यात्। अत्र असमराज्यस्य सकलेभ्यः 26,100 आसनेभ्यः 22,700 प्रत्याशिनः स्पर्धन्ते। राज्ये 2.5 कोटितः अपि अधिकं मतदातारः सन्ति। मतदानार्थं राज्ये 90,431,000 मतदानकेन्द्राणि स्थापितानि सन्ति। एतेषु मतदानकेन्द्रेषु 21,400 केन्द्राणि पूर्णतः महिलाभिः सञ्चाल्यमानानि सन्ति। निर्वाचनप्रक्रियायाः सुचारुसञ्चालनं सुनिश्चेतुं सर्वेषु अपि मतदानकेन्द्रेषु मतदानायोजनस्य प्रसारणव्यवस्था कृतङ्गता अस्ति। अवधेयं यत् 4 अपि राज्येषु अथ एकस्मिन् केन्द्रशासिते प्रदेशे मतानां गणना अग्रिमे मासे 4 दिनाङ्के भविष्यति। सममेव केरलं राज्यस्य विधानसभायाः 40,000 संख्याकेषु विधानसभासनेषु एकस्मिन्नेव चरणे मतदानं किञ्चित् कालानन्तरमेव समारब्धं स्यात्। आहत्य 83,800 संख्याकाः प्रत्याशिनः नैर्वाचनिकसमराङ्गणे सन्ति। एतदर्थं भूयोऽपि 63,000 मतदानकेन्द्राणि विनिर्मितानि सन्ति, यस्य अन्तर्गतं सम्पूर्णे अपि राज्ये 76,000 संख्याकाः सुरक्षाकर्मिणः नियुक्ताः सन्ति। मतदानकारणात् अद्य केरलं राज्ये सार्वजनिकः अवकाशः अपि समुद्घुष्टः अस्ति। तत्रैव पुदुच्चेरी विधानसभायाः 30 आसनेभ्यः अपि किञ्चित् कालानन्तरम् एव मतदानं समारभेत। एकस्मिन्नेव चरणे आयोज्यमानाय निर्वाचनाय तत्र 94,200 प्रत्याशिनः निर्वाचनं स्पर्धन्ते। तावत् पुदुच्चेरी इत्यत्र 99,100 मतदानकेन्द्राणि स्थापितानि सन्ति। एतेषु 9,200 संवेदनशीलानि अथ 5 मतदानकेन्द्राणि अत्यन्तसंवेदनशीलानि घोषितानि सन्ति। तत्र प्रदेशे शान्तिपूर्णं मतदानं सुनिश्चेतुं सुदृढाः सुरक्षाव्यवस्थाः उपकल्पिताः सन्ति। तत्र हि पुदुच्चेरी इत्यस्य
संस्कृतिरिक्थप्रदर्शनपराणि विषयाधृतानि मतदानकेन्द्राणि अपि स्थापितानि सन्ति। तत्रापि प्रदेशे मतदानकेन्द्रेषु प्रसारणसुविधा अथ आवश्यकाधारसुविधाः प्रकल्पिताः सन्ति। अद्य तमिलनाडुराज्ये एकस्य चरणस्य मतदानार्थम् अथ पश्चिमबङ्गालराज्ये प्रथमचरणस्य मतदानाय नामाङ्कनप्रत्यावर्तनस्य अन्तिमं दिनम् अस्ति। अद्यैव पश्चिमबङ्गालराज्ये द्वितीयचरणस्य मतदानार्थं नामाङ्कनप्रवेशप्रक्रियायाः अपि अन्तिमं दिनम् अस्ति इति एव अवधातव्यः विषयः। प्रधानमन्त्री नरेन्द्र मोदी अद्य पश्चिमबङ्गालं गच्छेत्। तत्र हि आयोजयिष्यमाणाय आगामि निर्वाचनाय प्रधानमन्त्री नरेन्द्र मोदी पुनः अपि अद्य निर्वाचनप्रचारं कुर्यात्। अत्रान्तरे असौ तत्र तिस्रः जनसभाः सम्बोधयेत् अथ भाजपादलसमर्थने जनमतं प्राप्तुं प्रयासं कुर्यात्। भारतं संयुक्तराज्य अमेरिका ईरान देशयोः मिथः सञ्जातस्य युद्धविरामस्य स्वागतं कृतवत्। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवालः अन्तःमन्त्रालयीय पत्रकारवार्तासम्मेलने समसूचयत् यत् वयम् अस्य युद्धविरामस्य स्वागतं कुर्मः अथ आशां कुर्मः यत् पश्चिमैशियाक्षेत्रे स्थायिशान्तिः स्थापिता भवेत्। असौ अग्रे कथितवान् यत् होर्मुज़् जलडमरुमध्य इत्याख्यस्य पोतस्थलस्य माध्यमेन नौवहनस्य निर्बाधगत्या आवागमनम् अथ वैश्विकव्यापारस्य अपि प्रवाहः सुचारुरीत्या भविष्यति इति विश्वासः अस्ति। तत्रैव विदेशमन्त्री डॉक्टर एस जयशंकरः एप्रिल मासस्य 9-10 च दिनाङ्के मॉरिशस् देशस्य आधिकारिकयात्रार्थं गच्छेत्, यत्र असौ 9 हिन्दमहासागरसम्मेलने भागं स्वीकुर्यात्। यात्रावधौ विदेशमन्त्री मॉरिशस् देशस्य शीर्षनेतृभिः समं मन्त्रणां समाचरेत् अथ भारत मॉरिशस् देशयोः मध्ये द्विपक्षीयसम्बन्धानां समीक्षां कुर्यात्। विदेशमन्त्री डॉक्टर एस जयशंकरः एतस्मिन् सम्मेलने मुख्यं वक्तव्यमपि प्रकाशयेत्। सम्मेलनात् पृथक् विदेशमन्त्री अपरदेशानां स्वीयैः समकक्षैः साकं चर्चामपि कुर्यात्। यात्रायाः द्वितीये चरणे विदेशमन्त्री एप्रिल मासस्य 11-12 दिनाङ्के संयुक्तारबामीरात् देशस्य आधिकारिकीं यात्रां कुर्यात् इत्यस्ति विशेषवार्ता। तत्र हि विदेशमन्त्री डॉक्टर एस जयशंकरः दिल्ली स्थिते हैदराबाद हाउस इत्यत्र बांग्लादेशस्य विदेशमन्त्रिणा खालिलुर रहमान इत्यमुना साकं मेलनम् अकरोत्। तावत् उभौ अपि नेतारौ द्विपक्षीयसम्बन्धानां विभिन्नेषु क्षेत्रेषु चर्चां कृतवन्तौ। एतेन सममेव क्षेत्रीयेषु अथ वैश्विकप्रकरणेषु अपि विचाराणाम् आदानप्रदानम् अभवत्। केन्द्रीय मन्त्री अश्विनी वैष्णवः मन्त्रिमण्डलोपवेशनानन्तरं कृषकेभ्यः महत्वपूर्णाः घोषणाः कृतवान्। असौ कथितवान् यत् प्रशासनेन ऐषमः वर्षाकालिकसस्येभ्यः कृषकेभ्यः भूयोऽपि 41 कोटिरूप्यकाणां पोषकतत्त्वाधारिताय अनुमोदनाय स्वीकृतिः प्रदत्ता अस्ति। एतदनुदानं फास्टिस् पोटेशियम् इत्याभ्यां युक्तेभ्यः उर्वरकेभ्यः भविष्यति। अश्विनी वैष्णवः अग्रे कथितवान् यत् प्रशासनं भारतीयकृषकान् वैश्विकमूल्यस्थितातः अपाकर्तुं पूर्णतया प्रतिबद्धम् अस्ति। पत्तनपोतपरिवहन जलमार्गमन्त्रालयस्य अतिरिक्तसचिवः मुकेश मंगलः पत्रकारसम्मेलने संसूचितवान् यत् मन्त्रालयः एषः जलपोतस्वामिनां RPSL इत्येतेषां विभागानाम् अथ भारतीयाभियानानां समन्वयेन स्थितिषु सक्रियरूपेण निरीक्षणं विधीयमानमस्ति। असौ प्रतिपादितवान् यत् युद्धग्रस्तात् पश्चिमैशिया क्षेत्रात् मन्त्रालयेन अधुना यावत् भूयोऽपि 750 संख्याकानां भारतीयनाविकानां सुरक्षितं स्वदेशप्रत्यावर्तनं सुनिश्चितम् अस्ति। भारतीय नौसेनायाः प्रतिष्ठितेन प्रशिक्षणजलपोतेन INS सुदर्शिनी इत्याख्येन फ्रांस देशे आयोजिते सामुद्रिकमहोत्सवे एस्केलेस् सेटे इत्याख्ये प्रथमवारं भागः गृहीतः। यूरोपमहाद्वीपस्य बृहत्तमेषु सामुद्रिकमहोत्सवेषु अन्यः एस्केलेस् सेट् इत्यत्र भारतीयनौसेनायाः एतादृशी सहभागिता
भारतस्य सामुद्रिकरिक्थं वैश्विकमञ्चे प्रदर्शितं कृतम् अस्ति। INS सुदर्शिनी इत्याख्यः जलपोतः भारतीयनौसेनायाः प्रशिक्षणपरः जलपोतः अस्ति, यो हि गोवा शिपयार्ड इत्यत्र निर्मितः अस्ति। अथ 12अधिक-2000 वर्षे भारतीयनौसेनायां सम्मिलितः जातः। विदेशवार्तायाम् ईरान देशेन होर्मुज़ स्ट्रेट् इत्याख्यः मार्गः पुनः पिनद्धः अस्ति। लेबनान क्षेत्रमालक्ष्य इस्राएल देशेन कृतस्य आक्रमणस्य अनन्तरम् एषः निर्णयः गृहीतः गतः। अत्रान्तरे ट्रम्प नेतन्याहू इत्येताभ्यां वक्तव्यं प्रकाशितं यत् युद्धविरामोल्लङ्घने हिज़्बुल्ला इत्येतस्य सम्मेलनस्य कथमपि वार्ता नैव अस्ति। क्रीडावार्तायाम् एशिया मल्लयुद्धप्रतियोगितायां भारतेन इतोपि 3 पदकानि समर्जितानि। मल्लक्रीडकः नितीशः रजतपदकं, सचिन प्रिंस इत्येताभ्यां च कांस्यपदकं प्राप्तमस्ति। साम्प्रतं यावत् भारतेन आहत्य 5 पदकानि एतस्यां प्रतियोगितायां विजितानि सन्ति। एतेन सहैव वार्तासंस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।